आचार्यपर्यन्तां वन्दे श्रीगुरुपरम्परा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। सद्गुरु चरणकमलेभ्यो नमः। परात्पर गुरु चरणकमलेभ्यो नमः। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नागेन्द्रकन्या शिवखेचराभ्यां नमो नमः शङ्करपार्वतीभ्याम्। ॐ गङ्गातरङ्गरमणीयजटाकलापं गौरी निरन्तरविभूषितवामभागं नारायणं प्रियमदङ्गमदापहारं वाराणसीपुरपतिं भज विश्वनाथ। लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथ कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये। ॐ गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। अयोध्या मथुरा माया काशी काञ्ची अवन्तिका पुरुद्वारावती चैव सप्तैदा सिद्धिदायिका। ॐ गङ्गायै नमः। ॐ यमुनायै नमः। ॐ सरस्वत्यै नमः। करपात्रे गङ्गाम् आवाहयामि स्थापयामि पूजयामि। ॐ गङ्गादेव्यै नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। हमारा पूजा फestival खाते हैं हमारे यहाँ। प्रसादो ॐ माधवाय नमः। माधवं पुनादो हस्तो प्रक्षालनं ऋषिकेशाय गोविन्दाय नमो नमः। ॐ आत्मतत्त्वं शोधयामि नमः स्वाहा। ॐ शिवतत्त्वं शोधयामि नमः स्वाहा। ॐ विद्यातत्त्वं शोधयामि नमः स्वाहा। ॐ ह्रीं क्लीं चामुण्डाय विच्चय विद्यातत्त्वं शोधयामि नमः स्वाहा। अथ यजमाने भाले मङ्गलषष्ठीतिलका पवित्रे धारणामां पवित्रेष्ठो वैष्णव्यो सविदृपः प्रसवद्भुनामे छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपदे पवित्रभूतस्य कामः पुने तक्षके अम्मा। अथ यजमानो पवित्री धारणं क्रियात्। अथ शरीरोपरि जलं प्रक्षेप्य पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वा भूतानि जातवेदः पुनीहि मा। अथ यजमाने बाले मङ्गलषष्ठीतिलकं सुशिक्षा अहमक्षेभ्यां भूयासग्ं सूर्यामुखेन सुशितरणाभ्यां भूयासं मा। यजमाने बाले मङ्गलषष्ठीतिलकं निधाय अथ दक्षिणहस्ते जलम् आदाय पृथिवीमन्त्रस्य मेरूपस्य शेषतिलकं छन्दः गुरुमो देवता आसनसोऽसकरणे विनियोगः। पृथ्वी त्वयाधिता लोका देवी त्वं विष्णुनाधिता त्वां च धारे मां देवी पवित्रं कुरु चासन। अथ हस्ते क्षतान् पुष्पाणि गृहीत्वा इष्टदेवता कुलदेवता श्री सीतारामचन्द्रदेवता हनुमद्देवता सहितस्य मण्डपस्थ आवाहित पूजित ज्ञाता ज्ञात देवानां ध्यानम्। ॐ हरिः ओम्। भद्रां कर्णेभिः शृणुयाम देवा भद्रां पश्येमाक्षभिर्यत्राः स्थिरैरङ्गैष्टवाचो सुस्तनो भृव्यसे महिदेवहितं ददायुः शतमिन्नु शरदोऽयं विदेवायद्रानस्मराजरसं तनो नाम पुरासो युग्रपितरो भवन्ति मानो मधिरारेरिकदायुर्गन्धोः अदिर्द्यौरदितिरन्तर्क्षमदितिर्माता स पिता स विरह विश्वेद्देवा अदितिः पञ्चदनाय ददृजातमदितिर्जनित्वम्भ द्यौः शान्तिरन्तरिक्षको शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वेद्देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि यतो यतः समीहसे ततो न अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु सर्वपुत्रशान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामाहेश्वराभ्यां नमः। वारेणग्रभाभ्यां नमः। सजीपुरन्द्राभ्यां नमः। मातापितृकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। एतत्गुणप्रधानदेवताभ्यो नमः। ब्रह्मादिब्रह्मादिभ्यै नमः। श्री सीतारामचंद्रदेवताभ्यो नमः। श्री राधारमणो विजेतेतराम ॐ शुद्धबुद्धसहिताय श्रीमन्महागणाधिपतये नमः। विनायकं गुरुर्भानु ब्रह्मविष्णुर्महेश्वरा सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये सर्वपूजार्थसिद्धये मङ्गलमूर्तये नमः। अथ सङ्कल्पः। ॐ सूर्यः सोमो यमः कालो महाभूतानि पञ्च च एते सुवासुवस्यैव कर्मणो नो साक्षिणः। जले विष्णुस्थले विष्णु विष्णु पर्वतमस्तके ज्वालामालाकुले विष्णु सर्वं विष्णुर्मयं जगत्। ॐ विष्णु विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञा प्रवर्तमानस्य अद्य पूर्वोच्चारित ग्रहगुणगणविशेषणविशिष्टायां शुभपुण्यतीथौ नाम्नोः। अपना नाम रख लेंगे सभी लोग। बोलिए शर्माः मम आत्मनः श्रुति स्मृति पुराणोक्त वेदोक्त पुण्य फल प्राप्ति कामना सिद्ध्यर्थ समस्त नगरवासीनां क्षेत्रवासीनां कल्याणार्थ हेतवे श्रीराम कथा चतुर्थ दिवसे सायंकालीन वेलाया श्री सीताराम चरणौ पूजन व्यासपीठ पूजन आचार्यादि वरण अहं च कारयिष्ये। ॐ जाग्रतो दूरमुदैति दैवां तदसुतस्य तथैवैति दूरङ्गमं ज्योतिघां ज्योतिरेका तन्मे मनः शिवसङ्कल्पमस्तु। सङ्कल्पं परिपूर्णमस्तु। अस्तु सङ्कल्पं परिपूर्णमस्तु। शुभं भवतु शुभं भवतु शुभानि शुभं भवतु। हस्ते अक्षतान् पुष्पाणि गृहीत्वा अब हाथ में अक्षत पुष्प लेके सभी लोग श्री सीताराम चंद्र भगवान का ध्यान करते हुए हनुमान जी महाराज से प्रार्थना करेंगे कि आपके आपके नगरवासियों की जो भी मनोकामना हो भगवान उस मनोकामना को पूर्ण करें। ओम नीलांबुज श्यामल कोमलांग सीता समारो पिता वाम भाग पाणौ महासायक चारुचाप नमामि राम रघुवंशनाथ मनोजवं मारुततुल्यवेगं जितेन्द्रियं धीमतां वरिष्ठं वातात्मजं नरयोधमोख्यं श्रीरामदूतं। शरणं प्रपद्ये। अतुलितबलधामां हेमशैलाभदेह धनुजमनिकृशानां ज्ञानिनामाग्रगण्यं सकलगुणनिधानं वानराणामधीश रघुपतिप्रियभक्तं वातजातं नमामि। ॐ श्री सीतारामचन्द्रदेवताभ्यो नमः। हनुमद्देवताभ्यो नमः। ध्यानं ध्यानार्थे आत्मार्थे गन्धाक्षतपुष्पाणि समर्पयामि। नमस्करोमि। चढ़ा के सभी लोग प्रणाम कर लेंगे। अथ समर्पणं चतुर्थवारं जलं प्रक्षेप्य ॐ देवस्त्वा सवितुः प्रसवावानस्य महिमा दोजायास्य पूर्वः पादो सपित्वा भूता त्रिपादस्यामृतं देवे त्रिपादोर्ध्व उदैरपुरुषः पादोसेहा भवत् पुनः तथापि त्वं अभि एतानि पाद्योपाद्य हस्तोर्घ्यं मुखे आचमनीयं जलं मध्ये मध्ये पानीयं सर्वाङ्गे स्नानीयं जलं समर्पयामि। ॐ भूर्भुवः श्री सीतारामचंद्र देवताभ्यो नमः। अथ चंदनानुफल स्नान। अब प्रतिमा पे चंदन लगाएंगे। ॐ गन्धद्वारां दुराधर्षां नित्यपुष्टां करीश्रीं ईश्वरीं सर्वभूतानां तामिहोपवेश्रिया तिलकां च महत्पुण्यं पवित्रां पापनाशनां आपदामहरते नित्यं लक्ष्मी तिष्ठतु सर्वदा। ॐ त्वां गन्धर्वाय कर्णस्त्वामेन्द्रस्त्वां बृहस्पतिः त्वामोखदेशो मो राजा विद्वान् क्षमादमुच्यत। तिलकादिभरणस्तारं समर्पयामि। चन्दनान्ते अक्षतान् समर्पयामि। पुष्पं पुष्पमाला। ओघदेः प्रतिमातुर्वां पुष्पवतेः प्रसूवरेः अस्वा इव सदिद्वरेर्विरोधः पारविष्टवः पुष्पपुष्पमालां समर्पयामि। ॐ भूर्भुवः श्री सीतारामचन्द्रदेवताभ्यो नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। प्रत्यक्षधूपं च दीपम्। ॐ हरिः ॐ धूरसुधर्पधर्पन्तं धुर्पतां योऽस्मान् धुर्पदितां धुर्पयं वयं धुर्पावः देवानामशिवनितमघोषश्रितमां पप्रितमां जुष्टतमां देवहूतमं वा धूपमाघ्रापयामि। धूपान्ते प्रदक्षदीपं दर्शयामि। ॐ चन्द्रमा मनसो जातचक्षोः सूर्यो अजायत श्रोत्राद्वायुसम्प्राणिसमुखान्यग्निरजायत। प्रत्यक्षधूपं च दीपं दर्शयामि। करौ संशोध्य हस्तौ प्रक्षालन। नाभ्यायासीदन्तरिक्षको शीर्षोर्द्योः समवर्तत हृदयाम्भो मृदुसः श्रोत्रा तथा लोकान् अकल्पयन् अन्नपदेन श्यनो देह्यनवीमसि प्रपदातारन्तारिखौर्यन्न देहि पदे संसदुत्पदे। ॐ अन्नपूर्णायै नमः। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यार्थमेच्छां देहि पार्वती। माता च पार्वती देवी पिता देवो महेश्वर वन्दवासी भक्तास स्वदेशो भुवनेत्र्य अन्नपूर्णायै नमो नमः। अथ नैवेद्यान्ते पञ्चवारं जलं समर्पयामि। ॐ प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। मध्ये मध्ये पानीयमुत्तरापोषोत्तरस्नानं समर्पयामि। हृदयाः पूर्याः साधुराधे दक्षिणां समर्पयामि। अथ मन्त्रपुष्पाञ्जलि। सभी लोग हाथ में अक्षत पुष्प लेके श्री सीतारामचंद्र भगवान जी का ध्यान करते हुए प्रार्थना करेंगे। ॐ हरिः ॐ जग्नेन देवास्तानि धर्माणि प्रथमान्यासन्न देहनागं महिमानः सशस्त्र पूर्वे साध्याः सन्ति देवाः नाना सुगन्धिपुष्पाणि यथा कालो भवानि च पुष्पाञ्जलिर् मया दत्त गृहाणा परमेश्वर गृहाणानां परमेश्वरि मन्त्रपुष्पाञ्जलिं समर्पयामि। नमस्करोमि, प्रणमामि। चढ़ा के प्रणाम कर लेंगे सभी लोग। अथ दक्षिणहस्ते जलम् आदाय ॐ अनेन कृतार्चनेन पूजनेन श्री सीतारामचन्द्रदेवता पञ्चोपचारै पूजनं प्रियन्तां नमः। यदाक्षरा प्राभ्रष्टा मात्राहीनं जयद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। पापोऽहं पापकर्मापसम्भव त्राहि मां पार्वतीनाथ सर्वपापहरो भव सर्वकष्टहरो भव। ॐ नमो गुरुभ्यो गुरुपादुकाभ्यो नमो परेभ्यो परपादुकाभ्यो नमोऽस्तु लक्ष्मी पदुपादुकाभ्यो नमोऽस्तु सीता पदुपादुकाभ्यः। ॐ माल्यादीनि सुगन्धीनि माल्यत्यादीनि वै प्रभो मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्यता। पुष्पं पुष्मालिकां समर्पयामि। ॐ गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणे ईश्वरीं सर्वभूतानां तामिहोपहवे श्रियां पुष्पं पुष्पमालिकां समर्पयामि। ॐ नमो ब्राह्मण्यदेवाय गोब्राह्मण्यहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। ॐ आब्राह्मणा ब्राह्मणो ब्रह्मवर्चसी जायतामाराष्ट्रे राजन्यः सूरैकव्योद्व्याधिमहारथो जायतां गोभृते निर्भो दानवानासुः सत्ये पुरन्दिर्योगादिष्टोरथेष्ठाः सभेयो जजमान स जायतां निकामे निकामेनः पर्जन्यो भरगतो जयायः। ॐ भूर्भुवस्वः व्यासरूपाय नमः। ॐ भूर्भुवस्वः श्री सीतारामचन्द्रदेवताभ्यो नमः। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमः। प्रथम पतये वसिष्ठाय नमो नमः। ॐ सद्गुरुभ्यो नमः। परात्परगुरुचरणकमलेभ्यो नमः। सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। अथ आरार्तिक्य जले ज्वाला स्थले ज्वाला ज्वाला पर्वतमस्तके सर्वलोकव्यापिनी ज्वाला ज्वालादिभ्यै नमोस्तुते। सभी लोग अपने अपने स्थान पे खड़े हो जाएंगे। ओम हितगुं हविः प्रजननं मे अस्तु रसवीरगुं सर्वगणगुं सुस्तये आत्मसने प्रजासने पशुसने लोकसन्यभयसने अग्निः प्रजां बहुलां मे करत्वन्न पयोरेतोऽस्मासु दत्त। चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायस्य प्राणस्य मुखादग्निरजायत। आरार्थिव पार्थिवगुं रजः पितुरप्रायधामभिः दिवः सदा ते। तिष्ठते खां वर्तते तमः आराधिक्य। हे राजा राम तेरी आरती उतार, हे राजा राम तेरी आरती उतार, आरती उतारो प्यार तुझी को रिझाओ, आरती उतारो प्यार तुझी को मनाओ, हे राजा राम तेरी आरती उतारो, हे राजा राम तेरी आरती उतारो। कनक सिंहासन राजत जोरी, दशरथ नंदन जनक किशोरी, कनक सिंहासन राजत जोरी, दशरथ नंदन जनक किशोरी, युगल छवि को मैं मन में बसा।